पर्जन्यो वर्षतु फलवत्यो न ओषधयः पच्यन्ताम् योगक्षेमो नः कल्पताम्। अथ घनपाठः। ब्रह्मन् ब्राह्मणो ब्राह्मणो ब्रह्मन्ना ब्रह्मन् ब्राह्मणः ब्रह्मन् ब्राह्मणो ब्राह्मणो ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि ब्रह्मवर्चसि ब्राह्मणो ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसि ब्राह्मणो ब्रह्मवर्चसि ब्रह्मवर्चसि ब्राह्मणो ब्रह्मवर्चसि जायतां ब्रह्मवर्चसि ब्राह्मणो ब्रह्मवर्चसि जायतां ब्रह्मवर्चसि जायतां ब्रह्मवर्चसि जायतां ब्रह्मवर्चसि जायतामा ब्रह्मवर्चसि ते ब्रह्म वर्चसि जायतामास्मिन्नस्मिन्ना आस्मिन् राष्ट्रे राष्ट्रेऽस्मिन् राष्ट्रे अस्मिन् राष्ट्रे राजन्यो राष्ट्रेऽस्मिन् राष्ट्रे राजन्यः राष्ट्रे राजन्यो राष्ट्रे राजन्य इषद्यो राजन्यो राष्ट्रे राजन्य इषद्यः राजन्य इषव्यो राजन्य इषव्यशूर इषव्यो राजन्य इषव्यशूरः इषव्यशूरो महारथशूर इषव्यशूरो महारथः शूरो महारथो शूरो महारथो जायतां महारथशूरो महारथो जायतां महारथो जायतां महारथो जायतां दोग्ध्रि जायतां महारथो जायतां दोग्ध्रि महारथ इति महारथः जायतां दोग्ध्रि जायतां दोग्ध्रि धेनुर्दोग्ध्रि जायतां दोग्ध्रि धेनुः दोग्ध्रि धेनुर्दोग्ध्रि धेनुर्बोढा धेनुर्दोग्ध्रि धेनुर्बोढा धेनुर्बोढा नड्वान् बोढा धेनुर्बोढा नड्वान् बोढा नड्वान् आशुर नड्वान् बोढा नड्वान् आशुः अनड्वान् आशुर नड्वान् आशुः सप्तिः आशुर नड्वान् आशुः सप्तिः आशुः सप्तिः आशुराशुः सप्तिः पुरन्धिः सप्तिराशुराशुः सप्तिः पुरन्धिः सप्तिः पुरन्धिर्योषा पुरन्धिः सप्तिः पुरन्धिर्योषा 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 जिष्णुर्योषा पुरन्धिर्योषा जिष्णुः योषा जिष्णुर्योषा जिष्णुरथेष्ठा जिष्णुर्योषा जिष्णुरथेष्ठा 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 सधेयो रथेष्ठा जिष्णुरथेष्ठा सधेयः रथेष्ठा सधेयो रथेष्ठा सधेयो युवा सधेयो रथेष्ठा
रथेष्ठा रथेष्ठा सभेयो युवा रथेष्ठा इति रथेष्ठाः सभेयो युवा युवा सभेयः सभेयो युवा युवा सभेयः सभेयो युवा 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 युवास्यास्य युवा युवास्य आस्यास्यास्य यजमानस्य यजमानस्यास्यास्य यजमानस्य यजमानस्य यजमानस्यास्यास्य यजमानस्य वीरो वीरो यजमानस्यास्यास्य यजमानस्य वीरः यजमानस्य वीरो वीरो यजमानस्य यजमानस्य वीरो जायतां जायतां वीरो यजमानस्य यजमानस्य वीरो जायतां वीरो जायतां जायतां वीरो वीरो जायतां निकामे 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 जायतां वीरो वीरो जायतां निकामे निकामे जायतां निकामे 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 जायतां जायतां निकामे निकामे नो नो निकामे निकामे जायतां जायतां निकामे निकामे नः निकामे निकामे नो नो निकामे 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 नः पर्जन्यः पर्जन्यो नो निकामे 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 नः पर्जन्यः निकामे निकाम इति निकामे निकामे नः पर्जन्यः पर्जन्यो नो नः पर्जन्यो वर्षतु वर्षतु पर्जन्यो नो नः पर्जन्यो वर्षतु पर्जन्यो वर्षतु वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलिन्यः फलिन्यो वर्षतु पर्जन्यः पर्जन्यो वर्षतु फलिन्यः वर्षतु फलिन्यः फलिन्यो वर्षतु वर्षतु फलिन्यो नो नः फलिन्यो वर्षतु वर्षतु फलिन्यो नः फलिन्यो नो नः फलिन्यः फलिन्यो न ओषधय ओषधयो नो नः फलिन्यः फलिन्यो न ओषधयः न ओषधय ओषधयो नो न ओषधयः पच्यन्तां पच्यन्ताम् ओषधयो नो न ओषधयः पच्यन्ताम् ओषधयः पच्यन्तां पच्यन्ताम् ओषधय ओषधयः पच्यन्तां योगक्षेमो योगक्षेमः पच्यन्ताम् ओषधय ओषधयः पच्यन्तां योगक्षेमः पच्यन्तां योगक्षेमो योगक्षेमः पच्यन्तां पच्यन्तां योगक्षेमो योगक्षेमः पच्यन्तां पच्यन्तां योगक्षेमो नः योगक्षेमो नो नो योगक्षेमो योगक्षेमो न कल्पतां कल्पतां नो योगक्षेमो योगक्षेमो न कल्पतां योगक्षेम इति योग